గోవింద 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 गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रियवतु। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। वदन्त्यग्नौ अग्नौ ग्राम्यान् पशून् प्रदधाति दधाति शुचारण्यान् आरण्यानर्पयति अर्पयति किं ततः तत उच्छिगुंषति इति हिरण्येष्टका उपदधाति हिरण्येष्टका इति हिरण्या इष्टकाः उपदधात्यमृतम् उपदधातीत्युपदधाति अमृतं वै हिरण्यमृतेन अमृतेनैव एव ग्राम्येभ्यः पशुभ्यो भेषजम् पशुभ्य इति पशुभ्यः भेषजम् करोति नैनान् एनान् हिनस्ति प्राणः प्राणो वै प्राण इति प्राणः वै प्रथमा स्वयमातृण्णा व्यानः स्वयमातृण्णेति स्वयम् आतृण्णा व्यानो द्वितीया व्यान इति विअनः द्वितीया पानः अपानस्तृतीया अपान इत्यपानः तृतीयानु प्राण्याद् अन्यात् स्वयमातृण्णामुपधाय स्वयमातृण्णामिति स्वयम् आतृण्णाम् उपधाय प्राणेन उपधायेत्युपधाय प्राणेनैव प्राणेनेति प्राणेन एव प्राणगुंसम् प्राणमिति प्राणम् समर्थयति अर्धयति व्यन्यात् द्वितीयामुपधाय व्यानेन उपधायेत्युपधाय व्यानेनैव व्यानेनेति विअनेन एव व्यानगुंसम् व्यानमिति विअनम् समर्थयति अन्यात् तृतीयामुपधाय पानेन
उपधायेत्युपाधाय अपानेनैव अपानेनेत्यपानेन एवापानम् अपानगुंसम् अपानमित्यपानम् समर्थयति अर्थयत्यथो अथो प्राणैः अथो इत्यथो प्राणैरेव प्राणैरिति प्राणैः एवैनम् एनगुंसम् समिन्धे इन्धे भूः भूर्भुवः भुवः सुवः सुवरिति इति स्वयमातृण्णाः स्वयमातृण्णा उपा स्वयमातृण्णा इति स्वयम् आतृण्णाः उपदधाति दधातीमे इमे वै लोकाः लोकाः स्वयमातृण्णाः स्वयमातृण्णा एताभिः स्वयमातृण्णा इति स्वयम् आतृण्णाः एताभिः खलु खलु वै व्याहृतिभिः प्रजापतिः व्याहृतिभिरिति व्याहृतिभिः प्रजापतिः प्रजापतिरिति प्रजापतिः प्राजायत अजायत यदेताभिः एताभिर्व्याहृतिभिः व्याहृतिभिः स्वयमातृण्णाः व्याहृतिभिरिति व्याहृतिभिः स्वयमातृण्णा उपदधाति स्वयमातृण्णा इति स्वयम् आतृण्णाः उपदधातीमान् उपदधातीत्युपदधाति इमानेव एव लोकान् लोकानुपधाय उपधायैषु उपधायेत्युपधाय येषु लोकेषु लोकेष्वधि प्रजायते जायते प्राणाय प्राणाय व्यानाय ज्ञानाय पानाय ज्ञानायेति अनाय अपानाय वाचे अपानायेत्यपानाय वाचे त्वा चक्षुषे चक्षुषे त्वातया तया देवतयाङ्गिरस्वद् अंगिरस्वध्रुवा ध्रुवासीदा सीदाग्निना अग्निना वै देवाः सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमजिगागुंसन् तेन पतितुम् नाशक्नुवन् अशक्नुवन्ते त एताश्चतस्रः स्वयमातृण्णा अपश्यन् स्वयमातृण्णा इति स्वयम् आतृण्णाः अपश्यन्ताः ता उपादधत अदधत तेन सर्वतश्चक्षुषा सुवर्गम् सर्वतश्चक्षुषेति सर्वतः चक्षुषा सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमायन् आयनयत् यच्चतस्रः स्वयमातृण्णाः स्वयमातृण्णा
स्वयमादृण्णा इति स्वयम् आदृण्णाः दिक्षुपदधाति उपदधाति सर्वतश्चक्षुषा उपदधातीत्युपदधाति सर्वतश्चक्षुषैव सर्वतश्चक्षुषेति सर्वतः चक्षुषा एव तत् तदग्निना अग्निना यजमानः यजमानः सुवर्गं लोकं सुवर्गमिति सुवहागं लोकमेति एतीत्येति अग्नः आयाहि याहि वीतये वीतय इति इत्याह आहाह्वदा आह्वदैव एवैनम् एनमग्निम् अग्निं दूतं वृणीमहे वृणीमः इति इत्याह आहूत्वा हूत्वैव एवैनम् एनं वृणीतेऽग्निना अग्निनाग्निः अग्निः समिध्यते इध्यत इति इत्याह आहसं समिन्धे इन्ध एवैनम् एनमग्निः वृत्राणि जङ्घनदिति इत्याह आह समिद्ध इति समिद्धे अस्मिन् दधाति दधात्यग्नेः अग्नेः स्तोमं मनामः इति इत्याह आह मनुत एवैनम् एतानि वै वा अह्नागो अन्वहमित्यनु अहम् एवैनम् एनं चिनुते वा अह्नागो रूपाणि रुन्धे ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् सत्यात् यातयाम्नीरिति यातायाम्नीः अन्या इष्टका अयातयाम्नी लोकं पृणा अयातयाम्नीत्ययातायाम्नी लोकं पृणेति लोकं पृणा ऐन्द्राग्नीत्यैन्द्र अग्नि हि बार्हस्पत्येति इति ब्रूयादिन्द्राग्नी च इन्द्राग्नि इन्द्र अग्नि च हि देवानां बृहस्पतिश्च चायातयामानः अयातयामानोऽनुचरवति अयातयामान इत्ययातायामानः अनुचरवती भवति अनुचरवतीत्यनुचरवती भवत्यजामित्वाय अजामित्वाय नुष्टुभा
अजामित्वायेत्यजामि त्वाय अनुष्टुभानु अनुष्टुभेत्यनुस्तुभा अनुचरति चरत्यात्मा आत्मा वै वै लोकं पृणा प्राणः लोकं पृणेति लोकं पृणा प्राणोऽनुष्टुप् प्राण इति प्राणः अनुष्टुप्तस्मात् अनुष्टुभित्यनुस्तुप् तस्मात् प्राणः प्राणः सर्वाणि प्राण इति प्राणः सर्वाण्यङ्गानि अङ्गान्यनु अनुचरति चरति ताः ता अस्य सूददोहसः सूददोहस इति सूददोहसः इत्याह आह तस्मात् परुषि रसः परुषीति परुषि रसः सोमग्भिः श्रीणन्ति पृष्णय इति इत्याह अन्नं वै पृश्न्यन्नम् अन्नमेव अवरुन्धे रुन्धेऽर्कः अर्को वै वा अग्निरर्कः अर्कोऽन्नम् अन्नमेव अवरुन्धे रुन्धे जन्मन् देवानां विषस्त्रिषु त्रिष्वा आरोचने दिव इति इत्याह आहेवान् इमानेव अस्मै लोकान् ज्योतिष्मतः करोति यः यो वै वा इष्टकानां प्रतिष्ठां वेद प्रतिष्ठामिति प्रतिष्ठां वेद प्रत्येव एव तिष्ठति तया ध्रुवा सीदेति इत्याह आहैषा एषा वै वा इष्टकानां प्रतिष्ठायाः प्रतिष्ठेति प्रतिष्ठा य एवं वेद प्रत्येव एव तिष्ठति सुवर्गायेति सुवहागाय वा एष लोकाय चीयते यदग्निः अग्निर्वज्रः वज्र एकादशिनी यदग्नौ एकादशिनीं मिनुयात् वज्रेणैनम् एनगो सुवर्गादिति सुवहागात् लोकादन्तः दध्याद्यद् यन्न न मिनुयात् स्वरुभिः पशून् स्वरुभिरिति स्वरुभिः पशून् अर्धयेदेकयूपम् विनोति
एकयूपमित्येकायूपम् मिनोति नैनम् एनम् वज्रेण वज्रेण सुवर्गात् सुवर्गाल्लोकात् सुवर्गादिति सुवहागात् लोकादन्तर्दधाति अन्तर्दधातिना अन्तर्दधातीत्यन्तः दधाति न स्वरुभिः स्वरुभिः पशून् स्वरुभिरिति स्वरुभिः पशून् व्यर्थयति अर्धयति विवै वा एषः एष इन्द्रियेण इन्द्रियेण वीर्येण वीर्येण ऋध्यते यः योऽग्निम् अग्निम् चिन्वन्नधिक्रामति अधिक्रामत्यैन्द्रिया अधिक्रामतीत्यधिक्रामति ऐन्द्रियर्चा ऋचाक्रमणम् आक्रमणम् प्रति आक्रमणमित्याक्रमणम् प्रतीष्टका उपदध्यात् दध्यान्न नेन्द्रियेण इन्द्रियेण वीर्येण वीर्येण व्यर्थ्यते ऋध्यते रुद्रः रुद्रो वै वा एषः एष यदग्निः अग्निर्यस्य तस्य तिस्रः शरव्याः प्रतीची तिरश्च्यनूची अनूचीताभ्यः ताभ्यो वै वा एषः एष आवृष्ट्यते वृष्ट्यते यः योऽग्निम् अग्निम् चिनुतेऽग्निम् अग्निम् चित्वा तिसृधन्वमयाचितम् तिसृधन्वमिति तिसृधन्वम् अयाचितम् ब्राह्मणाय दद्यात्ताभ्यः ताभ्य एव नमः नमस्करोति करोत्यथो अथो ताभ्यः अथो इत्यथो ताभ्य एवात्मानम् आत्मानन्निः निष्क्रीणीते क्रीणीते यत्ते ते रुद्रपुरः पुरोधनुः तद्वातः वातो अनुवातु वातु ते तस्मै ते रुद्रसंवत्सरेण नमः संवत्सरेणेति संवत्सरेण नमस्करोमि करोमि यत्ते ते रुद्रदक्षिणा तद्वातः वातो अनुवातु वातु ते तस्मै ते रुद्रपरिवत्सरेण नमः परिवत्सरेणेति परिवत्सरेण नमस्करोमि करोमि यत्ते ते तद्वातः वातो अनुवातु वातु ते तस्मै ते रुद्रेदावत्सरेण नमः नमस्करोमि करोमि
यत्ते ते रुद्रा रुद्रोत्तराद् उत्तराद्धनुः उत्तरादित्युदोत्तराद् धनुस्तत् तद्वातः वातो अनु अनुवातो वातु ते तस्मै तस्मै ते रुद्रा रुद्रेदुवत्सरेण इदुवत्सरेण नमः इदुवत्सरेणेतीदुवत्सरेण नमस्करोमि करोमि यत् यत्ते ते रुद्रा रुद्रोपरि उपरि धनुः धनुस्तद् तद्वातः वातो अनु अनुवातो वातु ते तस्मै तस्मै ते रुद्रा रुद्रवत्सरेण वत्सरेण नमः नमस्करोमि करोमि रुद्रः रुद्रो वै वा एषः एष यद् यदग्निः अग्निः सः स यथा यथा व्याघ्रः व्याघ्रः क्रुद्धः क्रुद्धस्तिष्ठति तिष्ठत्येवम् एवं वै वा एषः एष एतर्हि सञ्चितम् सञ्चितमेतैः सञ्चितमिति सञ्चितम् उपतिष्ठते तिष्ठते नमस्कारैः नमस्कारैरेव नमस्कारैरिति नमः कारैः एवैनम् एनको शमयति शमयति येऽग्नयः अग्नयः पुरीष्याः प्रविष्टाः पृथिवीम् प्रविष्टा इति प्रविष्टाः पृथिवीमनु अन्वित्यनु तेषाम् त्वमसि अस्युत्तमः उत्तमः उत्तम इत्युतोत्तमः प्रणः नो जीवातवे सुवेति सुवा आपन्त्वा त्वाग्ने अग्ने मनसापम् आपन्त्वा त्वाग्ने अग्ने तपसापम् आपन्त्वा त्वाग्ने अग्ने दीक्षयापम् आपन्त्वा त्वाग्ने अग्न उपसद्भिरापम् उपसद्भिरित्युपसद्भिः आपन्त्वा त्वाग्ने अग्ने सुत्ययापम् आपन्त्वा त्वाग्ने अग्ने दक्षिणाभिरापम् आपन्त्वा त्वाग्ने अग्ने अवभृथेनापम् अवभृथेनेत्यवभृथेन आपन्त्वा त्वाग्ने अग्ने वशयापम् आपन्त्वा त्वाग्ने अग्ने स्वगाकारेणेति स्वगाकारेण इत्याह आहैषा एषा वै वा अग्नेराप्तिः आप्तिस्तया तयैव एवैनम् एनमाप्नोति आप्नोतीत्याप्नोति गायत्रेण पुरस्तादुपतिष्ठते प्राणमेव
प्राणमिति प्राणम् एवास्मिन् अस्मिन् दधाति दधाति बृहद्रथन्तराभ्याम् पक्षौ बृहद्रथन्तराभ्यामिति बृहद्रथन्तराभ्याम् पक्षाभोजः ओज एवास्मिन् अस्मिन् दधाति दधात्यर्धुस्थायज्ञायज्ञियेन अर्धुस्थायज्ञायज्ञियेन पुच्छमृदुषु ऋदुष्वेव एव प्रतितिष्ठति तिष्ठति पृष्ठैरुप उपतिष्ठते तिष्ठते तेजः तेजो वै पृष्ठानि तेजः तेज एवास्मिन् अस्मिन् दधाति प्रजापतिरग्निम् प्रजापतिरिति प्रजापतिः अग्निमसृजत असृजत सः अस्मात् सृष्टः परानैत्रम् तम् वारवन्तीयेन वारयत वारवन्तीयेनेति वारवन्तीयेन अवारयत तद्वारवन्तीयस्य वारवन्तीयत्वम् वारवन्तीयस्येति वारवन्तीयस्य वारवन्तीयत्वगुष्यैतेन वारवन्तीयत्वमिति वारवन्तीयत्वम् श्येतेन श्येदी अकुरुत तच्छैतस्य श्यैतत्वम् यत् शैतत्वमिति शैतत्वम् यद्वारवन्तीयेन वारवन्तीयेनोपतिष्ठते वारवन्तीयेनेति वारवन्तीयेन उपतिष्ठते वारयते उपतिष्ठत इत्युपतिष्ठते वारयत एवैनम् येन गृह्यैतेन श्यैतेन श्येदी कुरुते प्रजापतेर्हृदयेनापि पक्षम् प्रति पक्षम् उपतिष्ठते तिष्ठते प्रेमाणमेव अस्य गच्छति प्राच्या दिशा साधयामि गायत्रेण छन्दसाग्निना देवतयाग्नेः शीर्ष्णाग्नेः अग्नेः शिर उपदधामि दक्षिणया त्वा दिशा साधयामि त्रैष्टुभेन छन्दसेन्द्रेण देवतयाग्नेः अग्नेः पक्षेणाग्नेः उपदधामि प्रतीच्या त्वा दिशा साधयामि
साधयामि जागतेन जागतेन छन्दसा छन्दसा सवित्रा सवित्रा देवतया देवतयाग्नेः अग्नेः पुच्छेन पुच्छेनाग्नेः अग्नेः पुच्छम् उपदधामि दधाम्युदीच्य उदीच्या त्वा दिशा दिशा साधयामि साधयाम्यानुष्टुभेन आनुष्टुभेन छन्दसा आनुष्टुभेनेत्यानुस्तुभेन छन्दसा मित्रावरुणाभ्याम् मित्रावरुणाभ्याम् देवतया मित्रावरुणाभ्यामिति मित्रावरुणाभ्याम् देवतयाग्नेः अग्नेः पक्षेण पक्षेणाग्नेः अग्नेः पक्षम् उपदधामि दधाम्यूर्ध्वया ऊर्ध्वया त्वा दिशा दिशा साधयामि साधयामि पाङ्क्तेन पाङ्क्तेन छन्दसा छन्दसा बृहस्पतिना बृहस्पतिना देवतया देवतयाग्नेः अग्नेः पृष्ठेन पृष्ठेनाग्नेः अग्नेः पृष्ठम् उपदधामि दधामि यः यो वै वा अपात्मानमग्निम् अपात्मानमित्यपात्मानम् अग्निम् चिनुते चिनुते अपात्मामुष्मिन् अपात्मेत्यपात्मा अमुष्मिन् लोके लोके भवति यः सात्मानम् चिनुते सात्मानमिति सा आत्मानम् चिनुते सात्मामुष्मिन् सात्मेति सा आत्मा अमुष्मिन् लोके लोके भवत्यात्मेष्टकाः आत्मेष्टका आत्मेष्टका इत्यात्मा इष्टकाः उपदधाति दधात्येषः एष वै वा अग्नेः अग्नेरात्मा आत्मा सात्मानमेव सात्मानमिति सा आत्मानम् एवाग्निम् अग्निम् चिनुते चिनुते सात्मामुष्मिन् सात्मेति सा आत्मा अमुष्मिन् लोके लोके भवति यः य एवम् वेदेति वेद अग्न उदधेया उदध इत्युदधे याते त इषुर्युवा युवा नाम तया नः नो तस्यास्ते ते तस्यास्ते त उपजीवन्तः जीवन्तो भूयास्माग्ने अग्ने दुध्रगह्या किगुंशिलवन्या वन्यया याते
त इषुः इषुर्युवा युवा नाम नामतया तया नः नो मृडा मृडतस्याः तस्यास्ते ते नमः नमस्तस्याः तस्यास्ते त उपजीवन्तः जीवन्तो भूयास्म पञ्च वै वा एतेऽग्नयः अग्नयो यच्चितयः चितय उदधिरेव उदधिरित्युदधिः एव नाम प्रथमो दुध्रो द्वितीयः द्वितीयो गह्यस्तृतीयः तृतीयः किगुंशिलश्चतुर्थः चतुर्थो वन्यः पंचमस्तेभ्यः तेभ्यो यदाहुतिः आहुतिरित्याहुतिः न जुहुयादध्वर्युम् च यजमानम् च प्रदहेयुः दहेयुर्यद् यदेताः एता आहुतिर्जुहोति आहुतिरित्याहुतिः जुहोति भागधेयेनैव भागधेयेनेति भागधेयेन एनान् शमयति आर्तिमा आर्च्छति ऋच्छत्यध्वर्युः अध्वर्युर्न यजमानः यजमानो वाङ्मे आसन्नसोः प्राणः प्राणोक्ष्यो प्राण इति प्राणः अक्ष्योश्चक्षुः चक्षुः कर्णयोः श्रोत्रम् बाहुवोर्बलम् बलमूरुवोः ऊरुवो रोजः अरिष्टा विश्वान्यङ्गानि अङ्गानि तनुवा मे सह नमस्ते ते अस्तु मा हिगुंसीरप अपवै वा एतस्मात् प्राणाः क्रामन्ति प्राणा इति प्राणाः क्रामन्ति यः अग्निम् चिन्वन्नधिक्रामति अधिक्रामतीत्यधिक्रामति वाङ्मे आसन्नसोः प्राणः प्राण इति प्राणः इत्याह प्राणानेव प्राणानिति प्राणान् आत्मन् धत्ते यः यो रुद्रो अग्नौ यः यो
यः अप्सृत्यपूसु य ओषधीषु यः यो रुद्रः रुद्रो विश्वा भुवना विवेश आविवेश तस्मै आविवेशेत्या विवेश तस्मै रुद्राय नमः नमो अस्तु अस्त्वाहुतिभागाः आहुतिभागा वै आहुतिभागा इत्याहुतिभागाः वा अन्ये रुद्राः हविर्भागा अन्ये हविर्भागा इति हविर्भागाः श्रियः कान्ताय कल्याणनिधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ॐ।